श्री राम द्वारा रचित शंभु स्तुति। नमामि शंभुं पुरुषं पुराणं, नमामि सर्वज्ञं पारभावं, नमामि रुद्रं प्रभुमक्षयं तं, नमामि सर्वं शिरसा नमामि। नमामि देवं परं व्ययं तं, उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं, नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं, नमामि विश्वोद्धवीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि। नमामि गौरीप्रियं व्ययं तं, नमामि नित्यं क्षरं क्षरं तं, नमामि चिद्रूपमेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्याभयङ्करं पापि सदा नमामि। नमामि दातारं भीप्सितानां, नमामि सोमेश मुमेश माधो। नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं, नमामि पुण्यं सति सत्यतीतं, नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं, नमामि रूपाणि बहूनि दत्ते यो विश्वगुप्ता सत्सत्प्रणेता, नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकव्यं, तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं, नमामि दानप्रियमेष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रं प्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधर्मीशमीडियं उमाधवं देववरं नमामि। नमाम्यजादिस्फुरन्दरादिसुरासुरैरर्चितपादपद्मं, नमामि देवी मुखवादनानामिच्छार्थं क्षत्रियं य इच्छत्। पंचामृते ग्रन्थसु धूपदीपे विचित्रपुष्पे विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्री ब्रह्म महापुराणे शंभु स्तुति संपूर्ण।